ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 10 श्लोका 10। जानन् उपायम् अथ जानन् उपायम् अथ जानन्नुपायम् अथ जानन्नुपायमथ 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 देहम् अजः विभज्य देहम् अजः विभज्य देहम् अजः विभज्य देहमजो विभज्य देहमजो विभज्य देहमजो विभज्य जानन्नुपायमथ देहमजो विभज्य जानन्नुपायमथ देहमजो विभज्य जानन्नुपायमथ देहमजो विभज्य स्त्री पुंस भावं स्त्री पुंस भावं स्त्री पुंस भावम् अभजत् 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 स्त्री पुंस भावम् अभजत् स्त्री पुंस भावम् अभजत् स्त्री पुंस भावम् अभजत् स्त्री पुंस भावम् अभजत् मनु तत् वधूभ्यां मनु तत् वधूभ्यां मनु तत् वधूभ्यां मनु तद्वधूभ्यां मनु तद्वधूभ्यां मनु तद्वधूभ्यां स्त्री पुंस भावम् अभजन् मनु तद्वधूभ्यां स्त्री पुंस भावम् अभजन् मनु तद्वधूभ्यां स्त्री पुंस भावम् अभजन् मनु तद्वधूभ्यां जानन्नुपायमथ देहमजो विभज्य स्त्री पुंस भावम् अभजन् मनु तद्वधूभ्यां जानन्नुपायमथ देहमजो विभज्य स्त्री पुंस भावम् अभजन् मनु तद्वधूभ्यां जानन्नुपायमथ देहमजो विभज्य स्त्री पुंस भावम् अभजन् मनु तद्वधूभ्यां ताभ्यां च ताभ्यां च ताभ्यां च मानुषकुलानि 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 विवर्धयन् त्वं विवर्धयन् त्वं विवर्धयन् त्वं विवर्धयंस्त्वं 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 ताभ्यां च मानुषकुलानि ताभ्यां च मानुषकुलानि ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं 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 ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द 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 मारुतपुरेश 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 निरुन्धिरोगान् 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 गोविन्द मारुतपुरेश गोविन्द मारुतपुरेश गोविन्द मारुतपुरेश निरुन्धिरोगान् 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 गोविन्द मारुतपुरेश निरुन्धिरोगान् गोविन्द मारुतपुरेश निरुन्धिरोगान् गोविन्द मारुतपुरेश निरुन्धिरोगान् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंस भावमभजन् मनु त्वधूभ्यां जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंस भावमभजन् मनु त्वधूभ्यां जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंस भावमभजन् मनु त्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं
गोविन्दमारुतपुरेशनिरुन्धिरोगान् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेशनिरुन्धिरोगान्।